श्री गणेशाय नमः। श्री दुर्गा सप्तशती का यह श्लोक समस्त ग्रह बाधाओं को शांत करने वाला है। ओम ह्रीं नमः कृष्णवाससे सत्साहस्त्रहिंसनी सहस्रवदने महाबले अपराजिते प्रत्यंगिरे पदसैन्यं नवसैन्यं जलसैन्यं थलसैन्यं परसैन्यं परकर्म बिंधवंसनी परमंत्रोत साधनी सर्वभूतदमनी सर्वदेवान बंध बंध सर्वदुष्टान बंध बंध सर्वविद्यान छिंद छिंद क्षोभय क्षोभय पर्यंत्राणि स्फोटय स्फोटय सर्वशृंखलाद त्रोटय त्रोटय ज्वल ज्वाला जिहवे कराल प्रत्यम गिरे बदने ही नमः। सिंहारूढ़ा अतिकृष्णा डगी ज्वाला वक्तां भयंकरां शूलखड्गकरां वस्त्रे दधतीं नूतने भजे। ओम ऐं ह्रीं क्लीं चामुण्डाय।